ॐ रौद्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिवन्दोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अधकथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 48 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र गुणगुण च आमन्त्रणे अर्थे एतौ द्वौ धातु भवतः, यद्यपि पूर्वमपि तदुक्तम् एव आसीत्, नाम अस्य अर्थः सः पूर्वमपि उक्तः एव, परन्तु प्रकृते चकारात् केतेति नाम केतधातुः अपि ग्राह्यः इति काचित् पृथक् उक्तिः कृता। ततः कूणसङ्कोचने स्तेन चौर्ये एते धातवः पठिताः। ततः केवलाः आत्मनेपदिनः एव केचन धातवः आवर्गीयाः पठिताः। ते पदगतौ, गृहग्रहणे, मृग अन्वेषणे, कुहविस्मापने, शूरवीरविक्रान्तौ, स्थूलपरिबृंहणे, अर्थ उपयाज्ञायां, सत्रसन्तानक्रियायां, गर्वमाने एते आवर्गीयाः धातवः पठिताः। इदानीं तत्र अग्रे पठनीयमस्ति, परन्तु एकः विशेषः कः नाम गर्व इत्यत्र सिद्धान्तः कश्चन पठितः, सः अग्रेपि स्मर्तव्यः भविष्यति। कः? अदन्तत्वसामर्थ्यात् णिज्विकल्पः। नाम एतावता अदन्तकरणस्य प्रयोजनं यद्यदस्माभिः दृष्टं तत्तु प्रकारान्तरेणापि सिद्ध्यति इति तत्र अस्माभिः व्याख्यायां सुष्ठु दृष्टमेव। धातोः अन्तः उदात्तः लिटि आं च फलम् इति, नाम अदन्तकरणस्य एतत् द्वयं च फलं भवति इति। तेन गर्वते गर्वाञ्चक्रे इत्यादयः प्रयोगाः अपि सिद्ध्यन्ति इति अस्माकं कृते व्याख्यात्रापि बोधितम्। एवमेव मूत्रप्रस्रवणे इत्यादिषु अग्रे पठिष्यमाणेषु धातुषु अपि इत्थम् अस्माभिः द्रष्टव्यं भवेत्। एवं खलु? एतावान् विषयः गते पाठे प्रवृत्तः। किञ्च गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। धातोरन्त उदात्त इति तेन गर्वते इत्यत्र वर्गादकार उदात्तः फलति। अदन्तत्वाभावे तु गकारादकार उदात्तः स्यादिति भावः। लिट्याञ्चेति गर्वाञ्चक्रे इत्यत्र कास्यनेकाचः इत्यां प्रत्ययोऽप्यदन्तत्वस्य फलमित्यर्थः। अन्यथा अनेकाच्त्वाभावादां न स्यादिति भावः। एवमग्रेपीति मूत्रप्रस्रवणे इत्यादावित्यर्थः इत्यावर्गीयाः। एतावत्पर्यन्तः व्याख्यागतः भागः च दृष्टः। अयम् 48 पाठः चुरादिप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे चुरादिप्रकरणस्यास्य 49 पाठः, 49 वा पाठः आरब्धो भवति। अत्र अस्माभिः अग्रे धातुः पठनीयः वर्तते। सूत्रवेष्टने 8अधिक-9शततमः धातुः। सूत्रवेष्टने वेष्टनार्थकः अयं धातुः भवति। मूले तत्र रूपद्वयं दृश्यते। लटः सूत्रयति इति एकं,
लुङः असुसूत्रत् इति च अपरं किञ्च। अत्र तु सामान्यतया परस्मैपदरूपद्वयमेव दत्तम्। आत्मनेपदपक्षे अपि अत्र रूपाणि भविष्यन्ति णिचश्च। कुतः, यतः, अत्र नाम आवर्गीयाः तु गताः, तेषामेव विशेषेण आत्मनेपदविधानं कृतम्। अत्र तु णिचश्च इत्यस्य प्रवृत्तिः यथा पूर्वं भविष्यत्येव। व्याख्याता कथयति अनेकाच्त्वात् अशोपदेशत्वार्थम् अस्य अदन्तत्वम् इति न ततोऽस्य णिच् विकल्पः। नाम अदन्तत्वस्य अत्र प्रयोजनमस्ति। अनेकाच्त्वात् प्रकृते अयं धातुः शोपदेशः इति नास्ति। अतएव असुसूत्रत् इत्यत्र षत्वं न भवति। एवं खलु इति अत्र अदन्तकरणस्य प्रयोजनम् अस्ति। अतः ण्यन्तरूपाणि एव अत्र भविष्यन्ति, णिजभावपक्षे अत्र रूपाणि न भवन्ति इति अस्माभिः बुद्धौ स्थापनीयम्। तर्हि सूत्र इति धातोः णिचि अलोपे च सति सूत्री इति धातुः सिद्धो भवति। अतः लटि परस्मैपदपक्षे सूत्रयति, सूत्रयतः, सूत्रयन्ति, सूत्रयसि, सूत्रयथः, सूत्रयथ, सूत्रयामि, सूत्रयावः, सूत्रयामः। आत्मनेपदपक्षे सूत्रयते, सूत्रयेते, सूत्रयन्ते, सूत्रयसे, सूत्रयेथे, सूत्रयध्वे, सूत्रये, सूत्रयावहे, सूत्रयामहे। ततः लिटि परस्मैपदपक्षे सूत्रयाञ्चकार, सूत्रयाञ्चक्रतुः, सूत्रयाञ्चक्रुः, सूत्रयाञ्चकर्थः, सूत्रयाञ्चक्रतुः, सूत्रयाञ्चक्र, सूत्रयाञ्चकार, सूत्रयाञ्चकर, सूत्रयाञ्चकृभ, सूत्रयाञ्चकृम। भुविलिटि सूत्रयां बभूव, सूत्रयां बभूवतुः, सूत्रयां बभूवुः, सूत्रयां बभूविथ, सूत्रयां बभूवथुः, सूत्रयां बभूव, सूत्रयां बभूव, सूत्रयां बभूविव, सूत्रयां बभूविम। असिलिटि सूत्रयामास, सूत्रयामासतुः, सूत्रयामासुः, सूत्रयामासिथ, सूत्रयामासथुः, सूत्रयामास, सूत्रयामास, सूत्रयामासिव, सूत्रयामासिम। ततः लुटि परस्मैपदपक्षे सूत्रयिता नैव लिटि आत्मनेपदपक्षे सूत्रयाञ्चक्रे, सूत्रयाञ्चक्राते, सूत्रयाञ्चक्रिरे, सूत्रयाञ्चकृषे, सूत्रयाञ्चकृड्भे, नैव सूत्रयाञ्चकृषे, सूत्रयाञ्चक्राथे, सूत्रयाञ्चकृड्भे, सूत्रयाञ्चक्रे, सूत्रयाञ्चकृवहे, सूत्रयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे सूत्रयिता, सूत्रयितारौ, सूत्रयितारः, सूत्रयितासि, सूत्रयितास्थः, सूत्रयितास्था, सूत्रयितास्मि, सूत्रयितास्वः, सूत्रयितास्मः। आत्मनेपदपक्षे सूत्रयिता, सूत्रयितारौ, सूत्रयितारः, सूत्रयितासये, सूत्रयितासाथे, सूत्रयिताध्वे, सूत्रयिताहे, सूत्रयितास्वहे, सूत्रयितास्महे। ततः लृटि परस्मैपदपक्षे सूत्रयिष्यति, सूत्रयिष्यतः, सूत्रयिष्यन्ति, सूत्रयिष्यसि, सूत्रयिष्यथः, सूत्रयिष्यथ, सूत्रयिष्यामि, सूत्रयिष्यावः, सूत्रयिष्यामः। आत्मनेपदपक्षे सूत्रयिष्यते, सूत्रयिष्येते, सूत्रयिष्यन्ते, सूत्रयिष्यसे, सूत्रयिष्येथे, सूत्रयिष्यध्वे, सूत्रयिष्ये, सूत्रयिष्यावहे, सूत्रयिष्यामहे। ततः लोटि परस्मैपदपक्षे सूत्रयतु, सूत्रयतात्, सूत्रयतां, सूत्रयन्तु, सूत्रय, सूत्रयतात्, सूत्रयतं, सूत्रयत, सूत्रयाणि, सूत्रयाव, सूत्रयाम। आत्मनेपदपक्षे सूत्रयतां, सूत्रयेतां, सूत्रयन्तां, सूत्रयस्व, सूत्रयेथां, सूत्रयध्वं, सूत्रयै, सूत्रयावहै, सूत्रयामहै। लङि परस्मैपदपक्षे असूत्रयत्, असूत्रयताम्, असूत्रयन्,
असूत्रयः असूत्रयतम् असूत्रयत असूत्रयम् असूत्रयाव असूत्रयाम आत्मनेपदपक्षे असूत्रयत असूत्रयेताम् असूत्रयन्त असूत्रयथाः असूत्रयेथाम् असूत्रयध्वम् असूत्रये असूत्रयावहि असूत्रयामहि ततः विधिलिङ्गे परस्मैपदपक्षे सूत्रयेत् सूत्रयेतां सूत्रयेयुः सूत्रयेः सूत्रयेतं सूत्रयेत सूत्रयेयं सूत्रयेव सूत्रयेम आत्मनेपदपक्षे सूत्रयेत सूत्रयेयातां सूत्रयेरन् सूत्रयेथाः सूत्रयेयाथां सूत्रयेध्वम् सूत्रयेय सूत्रयेवहि सूत्रयेमहि ततः आशीलिङ्गे परस्मैपदपक्षे सूत्र्यात् सूत्र्यास्तां सूत्र्यासुः सूत्र्याः सूत्र्यास्तं सूत्र्यास्ता सूत्र्यासं सूत्र्यास्व सूत्र्यास्म आत्मनेपदपक्षे सूत्रयीशीष्ट सूत्रयीषीयास्तां सूत्रयीषीरन् सूत्रयीशीष्ठाः सूत्रयीषीयास्थां सूत्रयीषीध्वम् सूत्रयीषीय सूत्रयीषीवहि सूत्रयीषीमहि ततः लुङि परस्मैपदपक्षे असुसूत्रत् असुसूत्रताम् असुसूत्रन् असुसूत्रः असुसूत्रतम् असुसूत्रता असुसूत्रम् असुसूत्राव असुसूत्राम आत्मनेपदपक्षे असुसूत्रता असुसूत्रेताम् असुसूत्रन्ता असुसूत्रथाः असुसूत्रेथाम् असुसूत्रध्वम् असुसूत्रे असुसूत्रावहि असुसूत्रामहि ततः लृङि परस्मैपदपक्षे असूत्रयिष्यत् असूत्रयिष्यताम् असूत्रयिष्यन् असूत्रयिष्यः असूत्रयिष्यतम् असूत्रयिष्यत असूत्रयिष्यम् असूत्रयिष्याव असूत्रयिष्याम आत्मनेपदपक्षे असूत्रयिष्यत असूत्रयिष्येताम् असूत्रयिष्यन्त असूत्रयिष्यथाः असूत्रयिष्येथाम् असूत्रयिष्यध्वम् असूत्रयिष्ये असूत्रयिष्यावहि असूत्रयिष्यामहि ततः आम् प्रकृते तदेव न णिज्विकल्पस्तु न भवति इत्युक्तं व्याख्यात्रा तत्र स्पष्टीकरणं कृतमेव तदनन्तरं धातुः अस्ति मूत्र प्रस्रवणे इति लघुशङ्कार्थकरणे वा अथवा मूत्रकरणे अयं धातुः प्रयुज्यते तत्र प्रकृते तु मूले रूपद्वयं दृश्यते मूत्रयति मूत्रयते इति अत्र तु गतधातुवत् अदन्तकरणस्य प्रयोजनान्तरं नास्ति नाम लघुपदगुणस्य बाधो वा लुङि वा किञ्चन प्रयोजनम् अथवा यथा अशोपदेशत्वान्नशत्वम् इत्यादिकं तत्सर्वमत्र नास्ति अतः अदन्तकरणम् अस्य धातोः तत्र णिज्विकल्पे ज्ञापकं भवति अतः णिज् पक्षे रूपाणि भविष्यन्ति णिजभावपक्षे अपि रूपाणि अत्र भविष्यन्ति वदामः तत्र णिचि अलोपे च सति मूत्री इति धातुः भवति तत्र लटि परस्मैपदपक्षे मूत्रयति मूत्रयतः मूत्रयन्ति मूत्रयसि मूत्रयथः मूत्रयथ मूत्रयामि मूत्रयावः मूत्रयामः आत्मनेपदपक्षे मूत्रयते मूत्रयेते मूत्रयन्ते मूत्रयसे मूत्रयेथे मूत्रयध्वे मूत्रये मूत्रयावहे मूत्रयामहे ततः लिटि परस्मैपदपक्षे मूत्रयाञ्चकार मूत्रयाञ्चक्रतुः मूत्रयाञ्चक्रुः मूत्रयाञ्चकर्थ मूत्रयाञ्चक्रतुः मूत्रयाञ्चक्र मूत्रयाञ्चकार मूत्रयाञ्चकर मूत्रयाञ्चकृव मूत्रयाञ्चकृम ततः भुविलिटि मूत्रयां बभूव मूत्रयां बभूवतुः मूत्रयां बभूवुः मूत्रयां बभूविथ मूत्रयां बभूवथुः मूत्रयां बभूव मूत्रयां बभूव मूत्रयां बभूविव मूत्रयां बभूविम असिलिटि मूत्रयामास मूत्रयामासतुः मूत्रयामासुः मूत्रयामासिथ मूत्रयामासथुः मूत्रयामास
मूत्रयामास मूत्रयामासिव मूत्रयामासिम। ततः आत्मनेपदपक्षे मूत्रयाञ्चक्रे मूत्रयाञ्चक्राते मूत्रयाञ्चक्रिरे मूत्रयाञ्चकृषे मूत्रयाञ्चक्राथे मूत्रयाञ्चकृध्वे मूत्रयाञ्चक्रे मूत्रयाञ्चकृवहे मूत्रयाञ्चकृमहे। लुटि परस्मैपदपक्षे मूत्रयिता मूत्रयितारो मूत्रयितारः मूत्रयितासि मूत्रयितास्थः मूत्रयितास्थ मूत्रयितास्मि मूत्रयितास्वः मूत्रयितास्मः। आत्मनेपदपक्षे मूत्रयिता मूत्रयितारो मूत्रयितारः मूत्रयितासे मूत्रयितासाथे मूत्रयिताध्वे मूत्रयिताहे मूत्रयितास्वहे मूत्रयितास्महे। ततः लृटि परस्मैपदपक्षे मूत्रयिष्यति मूत्रयिष्यतः मूत्रयिष्यन्ति मूत्रयिष्यसि मूत्रयिष्यथः मूत्रयिष्यथः मूत्रयिष्यामि मूत्रयिष्यावः मूत्रयिष्यामः। आत्मनेपदपक्षे मूत्रयिष्यते मूत्रयिष्येते मूत्रयिष्यन्ते मूत्रयिष्यसे मूत्रयिष्येथे मूत्रयिष्यध्वे मूत्रयिष्ये मूत्रयिष्यावहे मूत्रयिष्यामहे। ततः लोटि परस्मैपदपक्षे मूत्रयतु मूत्रयतात् मूत्रयतां मूत्रयन्तु मूत्रय मूत्रयतात् मूत्रयतं मूत्रयता मूत्रयाणि मूत्रयाव मूत्रयाम। आत्मनेपदपक्षे मूत्रयतां मूत्रयेतां मूत्रयन्तां मूत्रयस्व मूत्रयेथां मूत्रयध्वं मूत्रयै मूत्रयावहै मूत्रयामहे। ततः लङि परस्मैपदपक्षे अमूत्रयत् अमूत्रयताम् अमूत्रयन् अमूत्रयः अमूत्रयतम् अमूत्रयता अमूत्रयम् अमूत्रयाव अमूत्रयाम। आत्मनेपदपक्षे अमूत्रयता अमूत्रयेताम् अमूत्रयन्त अमूत्रयथाः अमूत्रयेथाम् अमूत्रयध्वम् अमूत्रये अमूत्रयावहि अमूत्रयामहि। ततः विधिलिङ्गि परस्मैपदपक्षे मूत्रयेत् मूत्रयेतां मूत्रयेयुः मूत्रयेः मूत्रयेतं मूत्रयेता मूत्रयेयं मूत्रयेव मूत्रयेम। आत्मनेपदपक्षे मूत्रयेता मूत्रयेयातां मूत्रयेरन् मूत्रयेथाः मूत्रयेयाथां मूत्रयेध्वं मूत्रयेय मूत्रयेवहि मूत्रयेमहि। ततः आशीर्लिङ्गि परस्मैपदपक्षे मूत्र्यात् मूत्र्यास्तां मूत्र्यासुः मूत्र्याः मूत्र्यास्तं मूत्र्यास्त मूत्र्यासं मूत्र्यास्व मूत्र्यास्म। आत्मनेपदपक्षे मूत्रयीशीष्ट मूत्रयीषीयास्तां मूत्रयीषीरन् मूत्रयीशीष्ठाः मूत्रयीषीयास्थां मूत्रयीषीध्वं मूत्रयीषीय मूत्रयीषीवहि मूत्रयीषीमहि। ततः लुङि परस्मैपदपक्षे अमुमूत्रत् अमुमूत्रताम् अमुमूत्रन् अमुमूत्रः अमुमूत्रतम् अमुमूत्रत अमुमूत्रम् अमुमूत्राव अमुमूत्राम। आत्मनेपदपक्षे अमुमूत्रता अमुमूत्रेताम् अमुमूत्रन्त अमुमूत्रथाः अमुमूत्रेथाम् अमुमूत्रध्वम् अमुमूत्रे अमुमूत्रावहि अमुमूत्रामहि। ततः लृङि परस्मैपदपक्षे अमूत्रयिष्यत् अमूत्रयिष्यताम् अमूत्रयिष्यन् अमूत्रयिष्यः अमूत्रयिष्यतम् अमूत्रयिष्यत अमूत्रयिष्यम् अमूत्रयिष्याव अमूत्रयिष्याम। आत्मनेपदपक्षे अमूत्रयिष्यत अमूत्रयिष्येताम् अमूत्रयिष्यन्त अमूत्रयिष्यथाः अमूत्रयिष्येथाम् अमूत्रयिष्यध्वम् अमूत्रयिष्ये अमूत्रयिष्यावहि अमूत्रयिष्यामहि। ततः तत्र णिजभावपक्षे लटि मूत्रति मूत्रतः मूत्रन्ति मूत्रसि मूत्रथः मूत्रथ मूत्रामि मूत्रावः मूत्रामः। अनेकाच् अतः कास्यनेकाजां वक्तव्यः लिटि इति लिटि कृभ्वस्तीनाम् अनुप्रयोगः आम् प्रत्ययान्तात्। ततः मूत्राञ्चकार मूत्राञ्चक्रतुः मूत्राञ्चक्रुः मूत्राञ्चक्रथ चकर्थ मूत्राञ्चक्रतुः मूत्राञ्चक्र मूत्राञ्चकार मूत्राञ्चकर मूत्राञ्चक्रुः मूत्राञ्चक्र। एवं खलु भूविलिटि मूत्रां बभूव मूत्रां बभूवतुः मूत्रां बभूवुः
मूत्रां बभूविध मूत्रां बभूवथुः मूत्रां बभूव मूत्रां बभूव मूत्रां बभूविव मूत्रां बभूविम असिलिटि मूत्रामास मूत्रामासतुः मूत्रामासुः मूत्रामासिथ मूत्रामासतुः मूत्रामास मूत्रामास मूत्रामासिव मूत्रामासिम लुटि मूत्रिता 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 मूत्रितारो मूत्रितारः मूत्रितासि मूत्रितास्थः मूत्रितास्थ मूत्रितास्मि मूत्रितास्वः मूत्रितास्मः लृटि मूत्रिष्यति मूत्रिष्यतः मूत्रिष्यन्ति मूत्रिष्यसि मूत्रिष्यथः मूत्रिष्यथ मूत्रिष्यामि मूत्रिष्यावः मूत्रिष्यामः लोटि मूत्रतु मूत्रतात् मूत्रतां मूत्रन्तु मूत्रमूत्रतात् मूत्रतं मूत्रत मूत्राणि मूत्राव मूत्राम लङि अमूत्रत् अमूत्रताम् अमूत्रन् अमूत्रः अमूत्रतम् अमूत्रत अमूत्रम् अमूत्राव अमूत्राम विधिः मूत्रेत् मूत्रेतां मूत्रेयुः मूत्रेः मूत्रेतं मूत्रेत मूत्रेयं मूत्रेव मूत्रेम आशिलिङ्गि मूत्र्यात् मूत्र्यास्तां मूत्र्यासुः मूत्र्याः मूत्र्यास्तं मूत्र्यास्ता मूत्र्यासं मूत्र्यास्व मूत्र्यास्म लुङि अमूत्रीत् अमूत्रिष्टाम् अमूत्रिषुः अमूत्रीः अमूत्रिष्टम् अमूत्रिष्टा अमूत्रिषम् अमूत्रिष्व अमूत्रिष्म ततः लृङि अमूत्रिष्यत् अमूत्रिष्यताम् अमूत्रिष्यन् अमूत्रिष्यः अमूत्रिष्यतम् अमूत्रिष्यत अमूत्रिष्यम् अमूत्रिष्याव अमूत्रिष्याम समीचीनम् इति एतद्धातोः रूपाणि भवन्ति। अग्रे धातुः वर्तते रूक्षपारुष्ये एवं खलु पारुष्यार्थे नाम रुक्षता इत्येतस्मिन् अर्थे अयं धातुः भवति। अत्रापि तदेव अदन्तकरणस्य प्रयोजनं अणिजभावपक्षोद्भावनं भवति। अस्तु तत्र णिचि अलोपे च सति रूक्षि इति धातुः भवति। अतः अस्य रूपाणि वदामः। लटि परस्मैपदपक्षे रूक्षयति रूक्षयतः रूक्षयन्ति रूक्षयसि रूक्षयथः रूक्षयथ रूक्षयामि रूक्षयावः रूक्षयामः। आत्मनेपदपक्षे रूक्षयते रूक्षयेते रूक्षयन्ते रूक्षयसे रूक्षयेथे रूक्षयध्वे रूक्षये रूक्षयावहे रूक्षयामहे। ततः लिटि परस्मैपदपक्षे रूक्षयाञ्चकार रूक्षयाञ्चक्रतुः रूक्षयाञ्चक्रुः रूक्षयाञ्चकर्थ रूक्षयाञ्चक्रतुः रूक्षयाञ्चक्र रूक्षयाञ्चकार रूक्षयाञ्चकर रूक्षयाञ्चकृव रूक्षयाञ्चकृव भुवि लिटि रूक्षयां बभूव रूक्षयां बभूवतुः रूक्षयां बभूवुः रूक्षयां बभूविथ रूक्षयां बभूवथुः रूक्षयां बभूव रूक्षयां बभूव रूक्षयां बभूविव रूक्षयां बभूविम असिलिटि रूक्षयामास रूक्षयामासतुः रूक्षयामासुः रूक्षयामासिथ रूक्षयामासथुः रूक्षयामास रूक्षयामास रूक्षयामासिव रूक्षयामासिम। आत्मनेपदपक्षे रूक्षयाञ्चक्रे रूक्षयाञ्चक्राते रूक्षयाञ्चक्रिरे रूक्षयाञ्चकृषे रूक्षयाञ्चक्राथे रूक्षयाञ्चकृढ्ढे रूक्षयाञ्चक्रे रूक्षयाञ्चकृवहे रूक्षयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे रूक्षयिता रूक्षयितारो रूक्षयितारः रूक्षयितासि रूक्षयितास्थः रूक्षयितास्थ रूक्षयितास्मि रूक्षयितास्वः रूक्षयितास्मः। आत्मनेपदपक्षे रूक्षयिता रूक्षयितारो रूक्षयितारः रूक्षयितासे रूक्षयितासाथे रूक्षयिताध्वे रूक्षयिताहे रूक्षयितास्वहे रूक्षयितास्महे। ततः लृटि परस्मैपदपक्षे रूक्षयिष्यति रूक्षयिष्यतः रूक्षयिष्यन्ति रूक्षयिष्यसि रूक्षयिष्यथः रूक्षयिष्यथ रूक्षयिष्यामि रूक्षयिष्यावः रूक्षयिष्यामः। आत्मनेपदपक्षे रूक्षयिष्यते रूक्षयिष्येते रूक्षयिष्यन्ते
रूक्षयिष्यसे रूक्षयिष्येथे रूक्षयिष्यध्वे रूक्षयिष्ये रूक्षयिष्यावहे रूक्षयिष्यामहे। ततः लोटि परस्मैपदपक्षे रूक्षयतु रूक्षयतात् रूक्षयतां रूक्षयन्तु रूक्षय रूक्षयतात् रूक्षयतं रूक्षयता रूक्षयाणी रूक्षयाव रूक्षयाम। आत्मनेपदपक्षे रूक्षयतां रूक्षयेतां रूक्षयन्तां रूक्षयस्व रूक्षयेथां रूक्षयध्वं रूक्षयै रूक्षयावहै रूक्षयामहै। ततः लङि परस्मैपदपक्षे अरूक्षयत् अरूक्षयताम् अरूक्षयन् अरूक्षयः अरूक्षयतम् अरूक्षयत अरूक्षयम् अरूक्षयाव अरूक्षयाम। आत्मनेपदपक्षे अरूक्षयत अरूक्षयेताम् अरूक्षयन्त अरूक्षयथाः अरूक्षयेथाम् अरूक्षयध्वम् अरूक्षये अरूक्षयावहि अरूक्षयामहि। ततः विधिलिङ्गि परस्मैपदपक्षे रूक्षयेत् रूक्षयेतां रूक्षयेयुः रूक्षयेः रूक्षयेतं रूक्षयेत रूक्षयेयं रूक्षयेव रूक्षयेम। आत्मनेपदपक्षे रूक्षयेत रूक्षयेयातां रूक्षयेरन् रूक्षयेथाः रूक्षयेयाथां रूक्षयेध्वं रूक्षयेय रूक्षयेवहि रूक्षयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे रूक्ष्यात् रूक्ष्यास्तां रूक्ष्यासुः रूक्ष्याः रूक्ष्यास्तं रूक्ष्यास्ता रूक्ष्यासं रूक्ष्यास्व रूक्ष्यास्म। आत्मनेपदपक्षे रूक्षयीषीष्ट रूक्षयीषीयास्तां रूक्षयीषीरन् रूक्षयीषीष्ठाः रूक्षयीषीयास्थां रूक्षयीषीध्वं रूक्षयीषीय रूक्षयीषीवहि रूक्षयीषीमहि। ततः लुङि परस्मैपदपक्षे अरुरूक्षत् अरुरूक्षताम् अरुरूक्षन् अरुरूक्षः अरुरूक्षतम् अरुरूक्षत अरुरूक्षम् अरुरूक्षाव अरुरूक्षाम। आत्मनेपदपक्षे अरुरूक्षता अरुरूक्षेताम् अरुरूक्षन्त अरुरूक्षथाः अरुरूक्षेथाम् अरुरूक्षध्वम् अरुरूक्षे अरुरूक्षावहि अरुरूक्षामहि। इति लुङ् लृङि परस्मैपदपक्षे अरूक्षयिष्यत् अरूक्षयिष्यताम् अरूक्षयिष्यन् अरूक्षयिष्यः अरूक्षयिष्यतम् अरूक्षयिष्यत अरूक्षयिष्यम् अरूक्षयिष्याव अरूक्षयिष्याम। आत्मनेपदपक्षे अरूक्षयिष्यत अरूक्षयिष्येताम् अरूक्षयिष्यन्त अरूक्षयिष्यथाः अरूक्षयिष्येथाम् अरूक्षयिष्यध्वम् अरूक्षयिष्ये अरूक्षयिष्यावहि अरूक्षयिष्यामहि। ततः णिजभावपक्षे लटि रूक्षति रूक्षतः रूक्षन्ति रूक्षसि रूक्षथः रूक्षतः रूक्षामि रूक्षावः रूक्षामः। लिटि कृञि लिटि रूक्षाञ्चकार रूक्षाञ्चक्रतुः रूक्षाञ्चक्रुः रूक्षाञ्चकरथ रूक्षाञ्चक्रतुः रूक्षाञ्चक्र रूक्षाञ्चकार रूक्षाञ्चकर रूक्षाञ्चकृप रूक्षाञ्चकृम। भुवि लिटि रूक्षां बभूव रूक्षां बभूवतुः रूक्षां बभूवुः रूक्षां बभूविथ रूक्षां बभूवथुः रूक्षां बभूव रूक्षां बभूव रूक्षां बभूविव रूक्षां बभूविम। असिलिटि रूक्षामास रूक्षामासतुः रूक्षामासुः रूक्षामासिथ रूक्षामासथुः रूक्षामास रूक्षामास रूक्षामासिव रूक्षामासिम। लुटि रूक्षिता रूक्षितारो रूक्षितारः रूक्षितासि रूक्षितास्थः रूक्षितास्थ रूक्षितास्मि रूक्षितास्वः रूक्षितास्मः। लृटि रूक्षिष्यति रूक्षिष्यतः रूक्षिष्यन्ति रूक्षिष्यसि रूक्षिष्यथः रूक्षिष्यथ रूक्षिष्यामि रूक्षिष्यावः रूक्षिष्यामः। लोटि रूक्षतु रूक्षतात् रूक्षतां रूक्षन्तु रूक्षरूक्षतात् रूक्षतं रूक्षत रूक्षाणि रूक्षाव रूक्षाम। लङि अरूक्षत् अरूक्षताम् अरूक्षन् अरूक्षः अरूक्षतम् अरूक्षत अरूक्षम् अरूक्षाव अरूक्षाम। विधिलिङि रूक्षेत् रूक्षेतां रूक्षेयुः रूक्षेः रूक्षेतं रूक्षेत रूक्षेयं रूक्षेव रूक्षेम। आशीर्लिङि रूक्ष्यात् रूक्ष्यास्तां रूक्ष्यासुः रूक्ष्याः रूक्ष्यास्तं रूक्ष्यास्त रूक्ष्यासं रूक्ष्यास्व रूक्ष्यास्म। लुङि अरूक्षीत् अरूक्षिष्टाम् अरूक्षिषुः
अरूक्षीः अरूक्षिष्टम् अरूक्षिष्टा अरूक्षिषम् अरूक्षिष्व अरूक्षिष्म लृङि अरूक्षिष्यत् अरूक्षिष्यताम् अरूक्षिष्यन् अरूक्षिष्यः अरूक्षिष्यतम् अरूक्षिष्यत अरूक्षिष्यम् अरूक्षिष्याव अरूक्षिष्याम इति अस्य धातोः रूपाणि भवन्ति। अग्रे धातुद्वयमस्ति पारतीरकर्मसमाप्तौ कर्मसमाप्त्यर्थे एतद् धातुद्वयं भवति। एवं खलु अत्रापि अदन्तकरणं नैव, अत्र तादृशः विचारः नास्ति। अस्य लुङादिषु प्रयोजनमस्ति अदन्तकरणस्य, लुङि अस्तु। ह्रस्वः यथा स्यात् अतः एव तत्र उक्तं मूले रूपद्वयं दत्तमस्ति धातुद्वयस्यापि अपपारत अपपारत अतितीरत इति। अस्तु, तत्र अभ्यासः ह्रस्वश्च सनोदभावे सत्येव लभ्यते। तर्हि तत्र पारधातोः णिचि अलोपे च सति पारि इति धातुः भवति। अस्य लटि परस्मैपदपक्षे पारयति पारयतः पारयन्ति पारयसि पारयथः पारयथ पारयामि पारयावः पारयामः। आत्मनेपदपक्षे पारयते पारयेते पारयन्ते पारयसे पारयेथे पारयध्वे पारये पारयावहे पारयामहे। लिटि परस्मैपदपक्षे पारयाञ्चकार पारयाञ्चक्रतुः पारयाञ्चक्रुः पारयाञ्चकर्थ पारयाञ्चक्रतुः पारयाञ्चक्र पारयाञ्चकार पारयाञ्चकर पारयाञ्चकृव पारयाञ्चकृम। ततः भुविलिटि पारयां बभूव पारयां बभूवतुः पारयां बभूवुः पारयां बभूविथ पारयां बभूवथुः पारयां बभूव पारयां बभूव पारयां बभूविव पारयां बभूविम। असिलिटि पारयामास पारयामासतुः पारयामासुः पारयामासिथ पारयामासथुः पारयामास पारयामास पारयामासिव पारयामासिम। आत्मनेपदपक्षे पारयाञ्चक्रे पारयाञ्चक्राते पारयाञ्चक्रिरे पारयाञ्चकृषे पारयाञ्चक्राथे पारयाञ्चकृध्वे पारयाञ्चक्रे पारयाञ्चकृवहे पारयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे पारयिता पारयितारौ पारयितारः पारयितासि पारयितास्थः पारयितास्थ पारयितास्मि पारयितास्वः पारयितास्मः। आत्मनेपदपक्षे पारयिता पारयितारौ पारयितारः पारयितासे पारयितासाथे पारयिताध्वे पारयिताहे पारयितास्वहे पारयितास्महे। ततः लृटि परस्मैपदपक्षे पारयिष्यति पारयिष्यतः पारयिष्यन्ति पारयिष्यसि पारयिष्यथः पारयिष्यथ पारयिष्यामि पारयिष्यावः पारयिष्यामः। आत्मनेपदपक्षे पारयिष्यते पारयिष्येते पारयिष्यन्ते पारयिष्यसे पारयिष्येथे पारयिष्यध्वे पारयिष्ये पारयिष्यावहे पारयिष्यामहे। ततः लोटि परस्मैपदपक्षे पारयतु पारयतात् पारयतां पारयन्तु पारय पारयतात् पारयतं पारयत पारयाणि पारयाव पारयाम। आत्मनेपदपक्षे पारयतां पारयेतां पारयन्तां पारयस्व पारयेथां पारयध्वं पारयै पारयावहै पारयामहै। ततः लङि परस्मैपदपक्षे अपारयत् अपारयताम् अपारयन् अपारयः अपारयतम् अपारयत अपारयम् अपारयाव अपारयाम। आत्मनेपदपक्षे अपारयत अपारयेताम् अपारयन्त अपारयथाः अपारयेथाम् अपारयध्वम् अपारये अपारयावहि अपारयामहि। ततः विधिलिङि परस्मैपदपक्षे पारयेत् पारयेतां पारयेयुः पारयेः पारयेतं पारयेत पारयेयं पारयेव पारयेम। आत्मनेपदपक्षे पारयेत पारयेयातां पारयेरन् पारयेथाः पारयेयाथां पारयेध्वं पारयेया पारयेवहि पारयेमहि। ततः आशीलिङि परस्मैपदपक्षे पार्यात् पार्यास्तां पार्यासुः पार्याः पार्यास्तं पार्यास्त पार्यासं पार्यास्व पार्यास्म। आत्मनेपदपक्षे
पारयिषीष्टपारयिषीयास्तां पारयिषीरन् पारयिषीष्ठाः पारयिषीयास्तां पारयिषीढ्वं पारयिषीयपारयिषीवहि पारयिषीमहि। लुङि परस्मैपदपक्षे अपपारत् अपपारताम् अपपारन् अपपारः अपपारतम् अपपारता अपपारम् अपपाराव अपपाराम। आत्मनेपदपक्षे अपपारता अपपारेताम् अपपारन्ता अपपारथाः अपपारेथाम् अपपारध्वम् अपपारे अपपारावहि अपपारामहि। ततः लृङि परस्मैपदपक्षे अपारयिष्यत् अपारयिष्यताम् अपारयिष्यन् अपारयिष्यः अपारयिष्यतम् अपारयिष्यत अपारयिष्यम् अपारयिष्याव अपारयिष्याम। आत्मनेपदपक्षे अपारयिष्यता अपारयिष्येताम् अपारयिष्यन्त अपारयिष्यथाः अपारयिष्येथाम् अपारयिष्यध्वम् अपारयिष्ये अपारयिष्यावहि अपारयिष्यामहि। ततः तीरधातोः णिचि अलोपे च सति तीरि इति धातुः भवति। अस्य लटिपरस्मैपदपक्षे तीरयति तीरयतः तीरयन्ति तीरयसि तीरयथः तीरयथ तीरयामि तीरयावः तीरयामः। आत्मनेपदपक्षे तीरयते तीरयेते तीरयन्ते तीरयसे तीरयेथे तीरयध्वे तीरये तीरयावहे तीरयामहे। लिटि परस्मैपदपक्षे तीरयाञ्चकार तीरयाञ्चक्रतुः तीरयाञ्चक्रुः तीरयाञ्चकर्थ तीरयाञ्चक्रतुः तीरयाञ्चक्र तीरयाञ्चकार तीरयाञ्चकार तीरयाञ्चकर तीरयाञ्चकृव तीरयाञ्चकृम। भुविलिटि तीरयां बभूव तीरयां बभूवतुः तीरयां बभूवुः तीरयां बभूविथ तीरयां बभूवथुः तीरयां बभूव तीरयां बभूव तीरयां बभूविव तीरयां बभूविम। असिलिटि तीरयामास तीरयामासतुः तीरयामासुः तीरयामासिथ तीरयामासथुः तीरयामास तीरयामास तीरयामासिव तीरयामासिम। आत्मनेपदपक्षे तीरयाञ्चक्रे तीरयाञ्चक्राते तीरयाञ्चक्रिरे तीरयाञ्चकृषे तीरयाञ्चक्राथे तीरयाञ्चकृढ्वे तीरयाञ्चक्रे तीरयाञ्चकृवहे तीरयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे तीरयिता तीरयितारौ तीरयितारः तीरयितासि तीरयितास्थः तीरयितास्थ तीरयितास्मि तीरयितास्वः तीरयितास्मः। आत्मनेपदपक्षे तीरयिता तीरयितारौ तीरयितारः तीरयितास्मि नैव तीरयितास् पुनः वदामि तीरयितारौ तीरयिता तीरयितारौ तीरयितारः तीरयितासे तीरयितासाथे तीरयिताद्वे तीरयिताहे तीरयितास्वहे तीरयितास्महे। ततः लृटि तीरयिष्यति तीरयिष्यतः तीरयिष्यन्ति तीरयिष्यसि तीरयिष्यथः तीरयिष्यथ तीरयिष्यामि तीरयिष्यावः तीरयिष्यामः। आत्मनेपदपक्षे तीरयिष्यते तीरयिष्येते तीरयिष्यन्ते तीरयिष्यसे तीरयिष्येथे तीरयिष्यध्वे तीरयिष्ये तीरयिष्यावहे तीरयिष्यामहे। ततः लोटि परस्मैपदपक्षे तीरयतु तीरयतात् तीरयतां तीरयन्तु तीरय तीरयतात् तीरयतं तीरयत तीरयाणि तीरयाव तीरयाम। आत्मनेपदपक्षे तीरयतां तीरयेतां तीरयन्तां तीरयस्व तीरयेथां तीरयध्वं तीरयै तीरयावहै तीरयामहि। लुङि परस्मैपदपक्षे नैव लङि परस्मैपदपक्षे अतीरयत् अतीरयताम् अतीरयन् अतीरयः अतीरयतम् अतीरयतः अतीरयम् अतीरयाव अतीरयाम। आत्मनेपदपक्षे अतीरयता अतीरयेताम् अतीरयन्त अतीरयथाः अतीरयेथाम् अतीरयध्वम् अतीरये अतीरयावहि अतीरयामहि। ततः विधिलिङि परस्मैपदपक्षे तीरयेत् तीरयेतां तीरयेयुः तीरयेः तीरयेतं तीरयेत तीरयेयं तीरयेव तीरयेम। आत्मनेपदपक्षे तीरयेता तीरयेयातां तीरयेरन् तीरयेथाः तीरयेयाथां तीरयेध्वं तीरयेय तीरयेवहि तीरयेमहि। आशीलिङि परस्मैपदपक्षे
तीर्यात् तीर्यास्तां तीर्यासुः तीर्याः तीर्यास्तं तीर्यास्ता तीर्यासं तीर्यास्व तीर्यास्म आत्मनेपदपक्षे तीरयीषीष्ट तीरयीषीयास्तां तीरयीषीरन् तीरयीषीष्ठाः तीरयीषीयास्थां तीरयीषीढ्वं तीरयीषीय तीरयीषीवहि तीरयीषीमहि। ततः लुङि परस्मैपदपक्षे अतितीरत् अतितीरताम् अतितीरन् अतितीरः अतितीरतम् अतितीरत अतितीरम् अतितीराव अतितीराम आत्मनेपदपक्षे अतितीरता अतितीरेताम् अतितीरन्ता अतितीरथाः अतितीरेथाम् अतितीरध्वम् अतितीरे अतितीरावहि अतितीरामहि। ततः लृङि परस्मैपदपक्षे अतीरयिष्यत् अतीरयिष्यताम् अतीरयिष्यन् अतीरयिष्यः अतीरयिष्यतम् अतीरयिष्यत अतीरयिष्यम् अतीरयिष्याव अतीरयिष्याम आत्मनेपदपक्षे अतीरयिष्यत अतीरयिष्येताम् अतीरयिष्यन्त अतीरयिष्यः अतीरयिष्येथाम् अतीरयिष्यध्वम् अतीरयिष्ये अतीरयिष्यावहि अतीरयिष्यामहि इति इमानि रूपाणि तीरधातोः भवन्ति। अग्रे धातुः वर्तते पुटसंसर्गे इति। संसर्गार्थकः अयं धातुः भवति। संसर्गः नाम सम्बन्धः। णिचि अलोपे अलोपस्य स्थानिवद्भावात् उपधागुणाभावे च पुटि इति धातुः भवति। अस्य लटिपरस्मैपदपक्षे पुटयति पुटयतः पुटयन्ति पुटयसि पुटयथः पुटयथ पुटयामि पुटयावः पुटयामः आत्मनेपदपक्षे पुटयते पुटयेते पुटयन्ते पुटयसे पुटयेथे पुटयध्वे पुटये पुटयावहे पुटयामहे। ततः लिटि परस्मैपदपक्षे पुटयाञ्चकार पुटयाञ्चक्रतुः पुटयाञ्चक्रुः पुटयाञ्चकर्थ पुटयाञ्चक्रतुः पुटयाञ्चक्र पुटयाञ्चकार पुटयाञ्चकर पुटयाञ्चक्रुव पुटयाञ्चक्रुम। ततः भुवि लिटि पुटयां बभूव पुटयां बभूवतुः पुटयां बभूवुः पुटयां बभूविथ पुटयां बभूवथुः पुटयां बभूव पुटयां बभूव पुटयां बभूविव पुटयां बभूविम असिलिटि पुटयामास पुटयामासतुः पुटयामासुः पुटयामासिथ पुटयामासथुः पुटयामास पुटयामास पुटयामासिव पुटयामासिम। ततः आत्मनेपदपक्षे पुटयाञ्चक्रे पुटयाञ्चक्राते पुटयाञ्चक्रिरे पुटयाञ्चकृषे पुटयाञ्चक्राथे पुटयाञ्चकृड्भे पुटयाञ्चक्रे पुटयाञ्चक्रुवहे पुटयाञ्चक्रुमहे। ततः लुटि परस्मैपदपक्षे पुटयिता पुटयितारौ पुटयितारः पुटयितासि पुटयितास्थः पुटयितास्थ पुटयितास्मि पुटयितास्वः पुटयितास्मः आत्मनेपदपक्षे पुटयितारौ पुटयिता पुटयितारौ पुटयितारः पुटयितासे पुटयितासाथे पुटयिताध्वे पुटयिताहे पुटयितास्वहे पुटयितास्महे। लृटि परस्मैपदपक्षे पुटयिष्यति पुटयिष्यतः पुटयिष्यन्ति पुटयिष्यसि पुटयिष्यथः पुटयिष्यथ पुटयिष्यामि पुटयिष्यावः पुटयिष्यामः आत्मनेपदपक्षे पुटयिष्यते पुटयिष्येते पुटयिष्यन्ते पुटयिष्यसे पुटयिष्येथे पुटयिष्यध्वे पुटयिष्ये पुटयिष्यावहे पुटयिष्यामहे। लोटि परस्मैपदपक्षे पुटयतु पुटयतात् पुटयतां पुटयन्तु पुटय पुटयतात् पुटयतं पुटयत पुटयानि पुटयाव पुटयामः आत्मनेपदपक्षे पुटयतां पुटयेतां पुटयन्तां पुटयस्व पुटयेथां पुटयध्वं पुटयै पुटयावहै पुटयामहै। ततः लङि परस्मैपदपक्षे अपुटयत् अपुटयताम् अपुटयन् अपुटयः अपुटयतम् अपुटयत अपुटयम् अपुटयाव अपुटयाम आत्मनेपदपक्षे अपुटयत अपुटयेताम् अपुटयन्त
अपुटयथाः अपुटयेथाम् अपुटयध्वम् अपुटये अपुटयावहि अपुटयामहि। ततः विधिलिङ्गे परस्मैपदपक्षे पुटयेत् पुटयेतां पुटयेयुः पुटयेः पुटयेतं पुटयेत पुटयेयं पुटयेव पुटयेम। आत्मनेपदपक्षे पुटयेता पुटयेयातां पुटयेरन् पुटयेथाः पुटयेयाथां पुटयेध्वं पुटयेय पुटयेवहि पुटयेमहि। ततः आशीलिङ्गे परस्मैपदपक्षे पुट्यात् पुट्यास्तां पुट्यासुः पुट्याः पुट्यास्तं पुट्यास्त पुट्यासं पुट्यास्व पुट्यास्म। आत्मनेपदपक्षे पुटयिषीष्ट पुटयिषीयास्तां पुटयिषीरन् पुटयिषीष्ठाः पुटयिषीयास्थां पुटयिषीढ्वं पुटयिषीय पुटयिषीवहि पुटयिषीमहि। तथा लुङि परस्मैपदपक्षे अपुपुटता अपुपुटेताम् अपुपुटन्त अपूपुटता अपूपुटेताम् अपूपुटन्त नैव। आत्म परस्मैपदपक्षे खलु अपूपुटता अपूपुटत् अपूपुटे अपूपुटताम् अपूपुटन् अपूपुटः अपूपुटतम् अपूपुटत अपूपुटम् अपूपुटाव अपूपुटाम। आत्मनेपदपक्षे अपूपुटता अपूपुटेताम् अपूपुटन्त अपूपुटथाः अपूपुटेथाम् अपूपुटध्वम् अपूपुटे अपूपुटावहि अपूपुटामहि। लृङि परस्मैपदपक्षे अपुटयिष्यत् अपुटयिष्यताम् अपुटयिष्यन् अपुटयिष्यः अपुटयिष्यतम् अपुटयिष्यत अपुटयिष्यम् अपुटयिष्याव अपुटयिष्याम। आत्मनेपदपक्षे अपुटयिष्यत अपुटयिष्येताम् अपुटयिष्यन्त अपुटयिष्यथाः अपुटयिष्येथाम् अपुटयिष्यध्वम् अपुटयिष्ये अपुटयिष्यावहि अपुटयिष्यामहि इति इमानि रूपाणि भवन्ति। ततः अग्रे धातुः दृश्यते धेकदर्शने इत्येके। अत्र मध्ये केचन धेक इति धातुमपि पठन्ति। लुङः रूपं दत्तम् अधिधेकत्। तत्र णिचि अलोपे च सति धेकि इति धातुः भवति। अस्य रूपाणि कथयामः। तत्र लटि परस्मैपदपक्षे धेकयति धेकयतः धेकयन्ति धेकयसि धेकयत्थः धेकयथ धेकयामि धेकयावः धेकयामः। ततः आत्मनेपदपक्षे धेकयते धेकयेते धेकयन्ते धेकयसे धेकयेथे धेकयध्वे धेकये धेकयावहे धेकयामहे। ततः लिटि परस्मैपदपक्षे धेकयाञ्चकार धेकयाञ्चक्रतुः धेकयाञ्चक्रुः धेकयाञ्चकर्थ धेकयाञ्चक्रतुः धेकयाञ्चक्र धेकयाञ्चकार धेकयाञ्चकर धेकयाञ्चक्रुव धेकयाञ्चक्रम। ततः भुविलिटि धेकयां बभूव धेकयां बभूवतुः धेकयां बभूवुः धेकयां बभूविथ धेकयां बभूवथुः धेकयां बभूव धेकयां बभूव धेकयां बभूविव धेकयां बभूविम। असिलिटि धेकयामास धेकयामासतुः धेकयामासुः धेकयामासिथ धेकयामासथुः धेकयामास धेकयामास धेकयामासिव धेकयामासिम। आत्मनेपदपक्षे धेकयाञ्चक्रे धेकयाञ्चक्राते धेकयाञ्चक्रिरे धेकयाञ्चकृषे धेकयाञ्चक्राथे धेकयाञ्चक्रिढ्वे धेकयाञ्चक्रे धेकयाञ्चक्रुवहे धेकयाञ्चक्रुमहे। ततः लुटि परस्मैपदपक्षे धेकयिता धेकयितारौ धेकयितारः धेकयितासि धेकयितास्थः धेकयितास्थ धेकयितास्मि धेकयितास्वः धेकयितास्मः। आत्मनेपदपक्षे धेकयिता धेकयितारौ धेकयितारः धेकयितासे धेकयितासाथे धेकयिताध्वे धेकयिताहे धेकयितास्वहे धेकयितास्महे। ततः लृटि परस्मैपदपक्षे धेकयिष्यति धेकयिष्यतः धेकयिष्यन्ति धेकयिष्यसि धेकयिष्यथः धेकयिष्यथ धेकयिष्यामि धेकयिष्यावः धेकयिष्यामः। आत्मनेपदपक्षे धेकयिष्यते धेकयिष्येते धेकयिष्यन्ते धेकयिष्यसे धेकयिष्येथे धेकयिष्यध्वे धेकयिष्ये धेकयिष्यावहे धेकयिष्यामहे। ततः लोटि परस्मैपदपक्षे
धेकयतु धेकयतात् धेकयतां धेकयन्तु धेकय धेकयतात् धेकयतं धेकयत धेकयानि धेकयाव धेकयाम आत्मनेपदपक्षे धेकयतां धेकयेतां धेकयन्तां धेकयस्व धेकयेतां धेकयध्वं धेकयै धेकयावहै धेकयामहै। ततः लङि परस्मैपदपक्षे अधेकयत् अधेकयताम् अधेकयन् अधेकयः अधेकयतम् अधेकयत अधेकयम् अधेकयाव अधेकयाम आत्मनेपदपक्षे अधेकयता अधेकयेताम् अधेकयन्त अधेकयथाः अधेकयेथाम् अधेकयध्वम् अधेकये अधेकयावहि अधेकयामहि। तथा विधिलिङ्गि परस्मैपदपक्षे धेकयेत् धेकयेतां धेकयेयुः धेकयेः धेकयेतं धेकयेत धेकयेयं धेकयेव धेकयेम आत्मनेपदपक्षे धेकयेत धेकयेयातां धेकयेरन् धेकयेथाः धेकयेयाथां धेकयेध्वं धेकयेय धेकयेवहि धेकयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे धेक्यात् धेक्यास्तां धेक्यासुः धेक्याः धेक्यास्तं धेक्यास्त धेक्यासं धेक्यास्व धेक्यास्म आत्मनेपदपक्षे धेकयीषीष्ट धेकयीषीयास्तां धेकयीषीरन् धेकयीषीष्ठाः धेकयीषीयास्थां धेकयीषीढ्वं धेकयीषीय धेकयीषीवहि धेकयीषीमहि। लुङि परस्मैपदपक्षे अधिधेकत् अधिधेकताम् अधिधेकन् अधिधेकः अधिधेकतम् अधिधेकत अधिधेकम् अधिधेकाव अधिधेकाम आत्मनेपदपक्षे अधिधेकता अधिधेकेताम् अधिधेकन्त अधिधेकथाः अधिधेकेथाम् अधिधेकध्वम् अधिधेके अधिधेकावहि अधिधेकामहि। लृङि परस्मैपदपक्षे अधेकयिष्यत् अधेकयिष्यताम् अधेकयिष्यन् अधेकयिष्यः अधेकयिष्यतम् अधेकयिष्यत अधेकयिष्यम् अधेकयिष्याव अधेकयिष्याम आत्मनेपदपक्षे अधेकयिष्यत अधेकयिष्येताम् अधेकयिष्यन्त अधेकयिष्यः अधेकयिष्येत् अधेकयिष्यः अधेकयिष्येत्थाम् अधेकयिष्यध्वम् अधेकयिष्ये अधेकयिष्यावहि अधेकयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे धातुः वर्तते नैव कत्र शैथिल्ये कत्रयति कत्रति कर्त इत्यप्येके इत्युक्तं कर्तयति कर्तति व्याख्याता कथयति कर्तति इत्यपि कथयति अदन्तसामर्थ्यात् अस्य णिज्विकल्प इति मत्वा आह कर्तयति कर्ततीति। अस्तु रूपाणि वदामः। आदौ कत्र इत्येतस्य रूपाणि वदामः। णिचः पक्षे णिचि किञ्च अलोपे कत्रि इति धातुः अत्र सिद्धः भवति। अस्य लटः परस्मैपदपक्षे कत्रयति कत्रयतः कत्रयन्ति कत्रयसि कत्रयत्थः कत्रयथ कत्रयामि कत्रयावः कत्रयामः आत्मनेपदपक्षे कत्रयते कत्रयेते कत्रयन्ते कत्रयसे कत्रयेथे कत्रयध्वे कत्रये कत्रयावहे कत्रयामहे। ततः लिटि परस्मैपदपक्षे कत्रयाञ्चकार कत्रयाञ्चक्रतुः कत्रयाञ्चक्रुः कत्रयाञ्चकर्थ कत्रयाञ्चक्रतुः कत्रयाञ्चक्र कत्रयाञ्चकार कत्रयाञ्चकर कत्रयाञ्चकृव कत्रयाञ्चकृम। भुवि लिटि कत्रयां बभूव कत्रयां बभूवतुः कत्रयां बभूवुः कत्रयां बभूविथ कत्रयां बभूवथुः कत्रयां बभूव कत्रयां बभूव कत्रयां बभूविव कत्रयां बभूविम। असि लिटि कत्रयामास कत्रयामासतुः कत्रयामासुः कत्रयामासिथ कत्रयामासथुः कत्रयामास कत्रयामास कत्रयामासिव कत्रयामासिम। समीचीनं। ततः आत्मनेपदपक्षे लिटि कत्रयाञ्चक्रे कत्रयाञ्चक्राते कत्रयाञ्चक्रिरे कत्रयाञ्चकृषे कत्रयाञ्चक्राथे कत्रयाञ्चकृड्वे कत्रयाञ्चक्रे कत्रयाञ्चकृवहे कत्रयाञ्चकृमहे।
ततः लुटि परस्मैपदपक्षे कत्रयिता कत्रयितारौ कत्रयितारः कत्रयितासि कत्रयितास्थः कत्रयितास्थ कत्रयितास्मि कत्रयितास्वः कत्रयितास्मः। आत्मनेपदपक्षे कत्रयिता कत्रयितारौ कत्रयितारः कत्रयितासे कत्रयितासाथे कत्रयिताद्वे कत्रयिताहे कत्रयितास्वहे कत्रयितास्महे। लृटि परस्मैपदपक्षे कत्रयिष्यति कत्रयिष्यतः कत्रयिष्यन्ति कत्रयिष्यसि कत्रयिष्यत्थः कत्रयिष्यथ कत्रयिष्यामि कत्रयिष्यावः कत्रयिष्यामः। आत्मनेपदपक्षे कत्रयिष्यते कत्रयिष्येते कत्रयिष्यन्ते कत्रयिष्यसे कत्रयिष्येथे कत्रयिष्यध्वे कत्रयिष्ये कत्रयिष्यावहे कत्रयिष्यामहे। ततः लोटि परस्मैपदपक्षे कत्रयतु कत्रयतात् कत्रयतां कत्रयन्तु कत्रय कत्रयतात् कत्रयतं कत्रयत कत्रयाणि कत्रयाव कत्रयाम। आत्मनेपदपक्षे कत्रयतां कत्रयेतां कत्रयन्तां कत्रयस्व कत्रयेथां कत्रयध्वं कत्रयै कत्रयावहै कत्रयामहै। लङि परस्मैपदपक्षे अकत्रयत् अकत्रयताम् अकत्रयन् अकत्रयः अकत्रयतम् अकत्रयता अकत्रयम् अकत्रयाव अकत्रयाम। आत्मनेपदपक्षे अकत्रयता अकत्रयेताम् अकत्रयन्ता अकत्रयथाः अकत्रयेथाम् अकत्रयध्वम् अकत्रये अकत्रयावहि अकत्रयामहि। ततः विद्रिङि परस्मैपदपक्षे कत्रयेत् कत्रयेतां कत्रयेयुः कत्रयेः कत्रयेतं कत्रयेता कत्रयेयं कत्रयेव कत्रयेम। आत्मनेपदपक्षे कत्रयेता कत्रयेयातां कत्रयेरन् कत्रयेथाः कत्रयेयाथां कत्रयेध्वं कत्रयेया कत्रयेवहि कत्रयेमहि। ततः आशीलिङि परस्मैपदपक्षे कत्रयात् कत्रयास्तां कत्रयासुः कत्रयाः कत्रयास्तं कत्रयास्ता कत्रयासं कत्रयास्व कत्रयास्म। आत्मनेपदपक्षे कत्रयीषीष्ट कत्रयीषीयास्तां कत्रयीषीरन् कत्रयीषीष्ठाः कत्रयीषीयास्थां कत्रयीषीध्वं कत्रयीषीय कत्रयीषीवहि कत्रयीषीमहि। ततः लङि परस्मैपदपक्षे अचकत्रत् अचकत्रताम् क्षन्तव्यः लुङि परस्मैपदपक्षे अचकत्रत् अचकत्रताम् अचकत्रन् अचकत्रथा अचकत्रः अचकत्रतम् अचकत्रता अचकत्रम् अचकत्राव अचकत्राम। आत्मनेपदपक्षे अचकत्रता अचकत्रेताम् अचकत्रन्ता अचकत्रथाः अचकत्रेथाम् अचकत्रध्वम् अचकत्रे अचकत्रावहि अचकत्रामहि। लृङि परस्मैपदपक्षे अकत्रयिष्यत् अकत्रयिष्यताम् अकत्रयिष्यन् अकत्रयिष्यः अकत्रयिष्यतम् अकत्रयिष्यत अकत्रयिष्यम् अकत्रयिष्याव अकत्रयिष्याम। आत्मनेपदपक्षे अकत्रयिष्यत अकत्रयिष्येताम् अकत्रयिष्यन्त अकत्रयिष्यथाः अकत्रयिष्येथाम् अकत्रयिष्यध्वम् अकत्रयिष्ये अकत्रयिष्यावहि अकत्रयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। णिजभावपक्षे लटि कत्रति कत्रतः कत्रन्ति कत्रसि कत्रतः कत्रतः कत्रामि कत्रावः कत्रामः। लिटि कत्रयाञ्चकार कत्रयाञ्चक्रतुः कत्रयाञ्चक्रुः कत्रयान् चकर्थ कत्रयाञ्चक्रतुः कत्रयाञ्चक्र कत्रयाञ्चकार कत्रयाञ्चक्र कत्रयाञ्चकृप कत्रयाञ्चकृम। भुवलिटि कत्रयां बभूव कत्रयां बभूवतुः कत्रयां बभूवुः कत्रयां बभूविथ कत्रयां बभूवथुः कत्रयां बभूव कत्रयां बभूव कत्रयां बभूविव कत्रयां बभूविम। असिलिटि कत्रयामास कत्रयामासतुः कत्रयामासुः कत्रयामासिथ कत्रयामासथुः कत्रयामास कत्रयामास कत्रयामासिव कत्रयामासिम। लुटि कत्रिता कत्रितारो कत्रितारः कत्रितासि कत्रितास्थः कत्रितास्थ कत्रितास्मि कत्रितास्वः कत्रितास्मः। लृटि कत्रिष्यति कत्रिष्यतः कत्रिष्यन्ति कत्रिष्यसि कत्रिष्यत्थः कत्रिष्यथः कत्रिष्यामि कत्रिष्यावः कत्रिष्यामः। लोटि कत्रतु कत्रतात् कत्रतां कत्रन्तु कत्र कत्रतात् कत्रतं कत्रत कत्राणि कत्राव कत्राम। लङि
अकत्रत् अकत्रताम् अकत्रन् अकत्रः अकत्रतम् अकत्रता अकत्रम् अकत्राव अकत्राम विधिलिङ्गि कत्रेत् कत्रेतां कत्रेयुः कत्रेः कत्रेतं कत्रेत कत्रेयं कत्रेव कत्रेम आश्लिङ्गि कत्र्यात् कत्र्यास्तां कत्र्यासुः कत्र्याः कत्र्यास्तं कत्र्यास्ता कत्र्यास्तं कत्र्यासं कत्र्यास्व कत्र्यास्म लुङि अकत्रीत् अकत्रिष्टाम् अकत्रिषुः अकत्रीः अकत्रिष्टम् अकत्रिष्टा अकत्रिषम् अकत्रिष्व अकत्रिष्म लृङि अकत्रिष्यत् अकत्रिष्यताम् अकत्रिष्यन् अकत्रिष्यः अकत्रिष्यतम् अकत्रिष्यता अकत्रिष्यम् अकत्रिष्याव अकत्रिष्याम इति कत्र धातोः रूपाणि भवन्ति। अत्र पाठभेदः यः अस्ति धातोः विषये कर्त इति तद् तस्य रूपाणि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अग्रिमे पाठे अन्येपि सैद्धान्तिकाः केचन विशेषाः पठनीयाः वर्तन्ते। गणसूत्रद्वयं पठनीयं वर्तते, तत्र विशेषाः सन्ति केचन। अस्तु। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरतिमन्तोष्टुयमानोऽप्यगुणो विभुर्जयते तरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च चुरादिप्रकरणस्यास्य अस्मत्क्रमे नवचत्वारिंशः पाठः अथवा ऊनपञ्चाशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।